श्रियैश्वर्यप्रजेशः वासुदेव परा वेदाः वासुदेव परा मुखाः वासुदेव परा योगाः वासुदेव परा क्रियाः वासुदेव परं ज्ञानं वासुदेव परं तपः वासुदेव परो धर्मो वासुदेव परा गतिः स एवेदं सहस्राग्रे भगवानात्ममायया सदसद्रूपया चासौ गुणमय्या गुणो विभुः तया विलसितेष्वेषु गुणेषु गुणवानिह अन्तःप्रविष्टः भाति विज्ञानेन विजृम्भितः यदा ह्यवहितो वाणिः दारुष्वेगसयोनिषु नानेव भाति विश्वात्मा भूतेषु तथा पुमान् असौ गुणमयै भावैः भूतसेष्वेन्द्रियात्मभिः स्वनिकृत्येषु निविष्टो भूते भूतेषु तद्गुणान् भावयत्येष चक्रेण लोकान् वै लोकभावनः लीलावताराजतो देवदेव्यनराजशो